वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते हार्दिकं स्वागतं व्याहरामि। अहं डॉक्टर एस.टी.के. रंगाचार्युलु आंध्रदेशे राजमहेन्द्रनगरे संस्कृतकलाशालायां प्राचार्यपदवीं निर्वूढ्य अनन्तरं ततो निवृत्तोऽस्मि। इदानीं सर्वतन्त्रस्वतन्त्रस्य वैयाकरणमूर्धन्यस्य श्रीभट्टोजीदीक्षितस्य वैयाकरणमतोन्मज्जननामक कारिकाग्रन्थस्य व्याख्यानभूते भूषणसारे कतिपय अंशान् मुख्यान् अंशान् अद्य प्रस्तौमि। प्रथमतः अरुणाधिकरणे पूर्वपक्षसिद्धान्तम् उद्दिश्य किंचित प्रस्तौमि। अरण्यापिंगाक्षाहेकान्या श्रियं गृह्णाति इति वाक्यविषये विशिष्टशक्त्यङ्गीकारे एव तादृश अधिकरण पूर्वपक्षः सिद्धान्तश्च उपपद्यते। अतः मीमांसाधिकरणं अस्मन् मतस्य अनुकूलमेव न प्रतिकूलम् इति वैयाकरणानाम् आशयः। तस्य विवरणं प्रस्तौमि। अनन्तरं वृत्तिविग्रहयोः समानार्थकत्वं, तत्र मीमांसकमतं यतो हि मीमांसकैरपि वृत्तिविग्रहयोः समानार्थकत्वं स्वीक्रियते एव, परन्तु विग्रहस्वरूपविषये किञ्चित् वैलक्षण्यं प्रदर्शितं तैः, तत्तु आर्षविरुद्धमिति। तस्य विवरणञ्च इदानीं प्रस्तौमि। एवं निषादस्थपत्यधिकरणं वर्तते मीमांसाशास्त्रे। विशिष्टशक्त्यनङ्गीकारे तदधिकरणं नोपपद्यते। पूर्वपक्षसिद्धान्तयोः व्याकुलतापत्तिः। अनन्तरं वृत्तौ विशिष्टशक्तिवादे विरोधः प्रसज्यते इति मीमांसकैः शंका उद्भाविता। सा च शंका परिहृता वैयाकरणैः दीक्षितगौण्डभट्टादिभिः। तस्य विवरणं च इदानीं प्रस्तौमि। विशिष्टशक्तिस्वीकारे अरुणाधिकरणसङ्गतिः। ज्योतिष्ठोमप्रकरणे अरुणयापिङ्गाक्षा एकः अन्या सोमं क्रीणाति इति वाक्यं श्रूयते। तत्र अरुणाशब्दः आकृत्यधिकरणन्यायेन आरुण्यगुणमात्रवचनः। पिङ्गे अक्षिणी यस्याः सा पिङ्गाक्षी, एकं हायनं यस्याः सा एकहायनी इति बहुव्रीहिसमासः। तत्र तद्रीत्या पिंगाक्षि एकहायिनी शब्दौ बहुव्रीहिसमासतया शक्त्या द्रव्यबोधकौ अन्यपदार्थस्य प्रधानत्वात् बहुव्रीहेश्च अन्यपदार्थे शक्तिरेव न तु लक्षणा इति मीमांसावार्तिकारैरपि उक्तम्। अतः तदर्थयोः क्रीणाधिकरणत्वम् अविवादम्। अतः अरुणिमानं प्रत्येव सन्देहः। किम् अरुणिमा वाक्याद्भित्वा प्रकरणेन प्राकरणिकेषु सोमादिसर्वद्रव्येषु निविशते यत् सोमादिव्यक्त्या प्रकृतकार्यं तदुरणया साधयेत् इति। किं क्रीणातिना सम्बध्य तत्साधनभूतायाम् एकः अन्यान् निविशति इति। न हि अरुणापदस्यापि गुणिनि शक्त्यङ्गीकारेण पिङ्गाक्षेकहायिनी शब्दयोरिव तस्यापि क्रीणातावेव युगपदन्वयसम्भवः इति वक्तुं नैव शक्यते। यतो हि अरुणाशब्दो हि गुणे सत्येव द्रव्ये प्रयुज्यते, न असति द्रव्ये इत्यन्वयव्यतिरेकाभ्याम्
ఆకృత్యధికరణన్యాయేన చ తస్య కేవల గుణవాచకత్వస్యేవ లాభేన ద్రవ్యస్య క్రియసాధనకర్తా సంభవః. ఏవంచ అరుణాపదస్య గుణవాచకత్వాభిధానాత్తు ద్రవ్యవాచకత్వాభావాత్తు క్రియసాధనత్వం న సంభవతి ఇతి క్రియసాధనత్వా సంభవః ఇది దోషः ఉద్భావితः. అన్యథా ప్రకరణేపి నివేశో న స్యాత్. అమూర్తత్వాత్ క్రియాభిః కారకత్వాచ్చ ద్రవ్యైః సంబంధా సంభవాత్. యతోహి శ్రౌత ఏకః యన్యవరోధేన క్రియే తదన్వయా సంభవః స్పష్ట ఏవ. నహి సత్యపి బలాబలే ద్రవ్యస్య వస్తుతః ఏకత్వేన విరోధాభావాత్తు అయుక్తం ఏతదితి వక్తుర్నైవ శక్యతే. అంతరంగ బహిరంగ భావేన క్రయేణ అన్వయే ద్రవ్యైక్యస్యేవ అభావాత్ ఏవంచ విశేషాభావాత్ అరుణాపదలక్షితం తదాక్షిప్తం వా ద్రవ్యం ప్రాకరణికం సర్వమేవేతి అరుణాధికరణే మీమాంసకః పూర్వపక్షः ఉపపాదితः. సమాసాదివృత్తౌ విశిష్టశక్తిం స్వీకర్తॄణాం వైయాకరణానాం మతమనుసృత్యైవ మీమాంసకైః అరుణాధికరణే ఉపపాదితः పూర్వపక్షः సంగచ్చతే. యతోహి తదస్యాస్తస్మిన్ మతుపు ఇది మదుపు విధాయకం సూత్రం. తద్వత్ అనేకమన్య పదార్థే ఇది సూత్రబోధిత బహువ్రీహిరపి సంబంధవాచకతయా పింగాక్ష్యాదిపదానాం సంబంధమాత్రబోధకత్వేన ద్రవ్యవాచిత్వాభావాత్తు అరుణాపదతుల్యతయా తదంశేపి పూర్వపక్షకరణ ద్రవ్యే తదకరణే నిర్ధరతాపత్తి. యథా అరుణాంశేషంకా కర్తవ్యా తదా ఏకాయిని పింగాక్షి అంశేపి పూర్వపక్ష కర్తవ్య ఖలు పరంతు అత్ర నాస్తి. అతః అరుణాంశే ఏవ పార్థక్యేన పూర్వపక్షకృతః తదంగసంగతిః. త్రిష్వపి లక్షితద్రవ్యవిధ్యుపపత్తౌ వాక్యభేదశంకాయాः నిర్బీజత్వాచ్చ బహువ్రీహావపి విశిష్టశక్తి అభ్యుపగమేతు పింగాక్ష్యాదీనాం శక్త్యైవ ద్రవ్యవాచిత్వాత్ పూర్వపక్ష అకరణం ఘటతే. తథా తయోః ద్రవ్యవాచిత్వాదేవ ఆరుణ్యాంశం మాత్రే ఏవ పూర్వపక్షకరణం చ సంగచ్చతే. తథా మీమాంసకైః ఏవం సిద్ధాంతితం ఆరుణ్యస్య స్వవాక్యోపాత్తద్రవ్యద్వారా అన్వయః తద్వారా క్రయసాధనత్వం. ఆరుణ్యస్య అరుణయా ఇది పదశక్త్యార్థస్య గుణరూప ఆరుణ్యస్య స్వవాక్యం అరుణాపదఘటితం అరుణయాపింగాక్షా ఏకాన్యా సోమం కిరణాతి ఇది వాక్యం అరుణయాపింగాక్ష్యా ఇత్యాదికం తస్మిన్నుపాత్తం యద్ద్రవ్యం తత్రైవ అన్వయేతి. ఏకహాయనీ చ గౌః ఏవం క్రమప్రాప్తత్వాత్ గవాతే క్రీణాతి ఇది మంత్రలింగాచ్చ. అయమపి సిద్ధాంతః విశిష్టశక్త్యనభ్యుపగమేన సంగచ్చతే. పింగాక్షేకహాయనీ శబ్దయోః ద్రవ్యవాచిత్వాభావాత్ ఆరుణ్యస్య స్వవాక్యోపాత్తద్రవ్యద్వారక క్రియసాధనత్వాసంభవాచ్చ. అతయేవ అర్ధేకత్వే ద్రవ్యగుణయోః ఐకకర్మ్యాన్ నియమః ఇది జైమిని సూత్రమపి సంగచ్చతే. ద్రవ్యగుణయోః ద్రవ్యగుణవాచకశబ్దయోః అర్ధైకత్వే పరస్పర అభేదాన్వయేన ఏకార్థబోధకత్వే సతి ఐకకర్మ్యాత్ విశిష్టైకస్య ఏకక్రియాసంబంధాత్ నియమః పరస్పర అవచ్ఛేదరూపః ఇది తత్సూత్రార్థః. తస్మాత్ బహువ్రీహావపి విశిష్టశక్తి
स्वीकारे भगवतः जैमिनेः सूत्रमपि अत्र गमकं भवति इति निश्चप्रचम्। लोके राजपुरुषः नीलोत्पलं चित्रकूट इत्यादि समासरूपाणि प्रयुज्यन्ते। तेषां विग्रहप्रदर्शनमपि वर्तते। राज्ञः पुरुषः नीलञ्च ततोत्पलञ्च चित्राः गावः यस्य इत्येवं रूपेण तयोः वृत्तिविग्रहयोः समानार्थकत्वं परिपालितं मीमांसकैः। वैयाकरणानां सिद्धान्ते वृत्तिविग्रहयोः समानार्थकत्वम् अवश्यं परिपालनीयम् इत्येव। तत्र व्यस्तसमस्तपदयोर्मध्ये समस्तपदस्य को वा अर्थः इति जिज्ञासायां तस्य विग्रहः प्रदर्श्यते। राज्ञः पुरुषः नीलञ्च ततोत्पलञ्च इत्येवं रूपेण कोऽयं विग्रहशब्दार्थः विभिन्नत्वेन ग्रहः विग्रहः। ग्रहशब्दः ज्ञानवाची। तथा च समासघटकपदानां राज्ञः पुरुषः नीलञ्च ततु उत्पलञ्च चित्राः गावः यस्य सः इत्येवं रूपेण प्रदर्शनमेव विग्रहः इत्युच्यते। अयमर्थः समर्थपदविधि सूत्रस्थ समर्थशब्देनैव बोध्यते। समर्थः शक्तः इत्यर्थः। कस्मिन् इति शङ्कायां विग्रहवाक्यार्थाभिधाने यः शक्तः स समर्थः इत्यर्थः आयाति। लोकेपि स्वकार्यनिष्पादनक्षमो हि समर्थः इत्युच्यते। शब्दानां स्वकार्यञ्च अर्थप्रतिपादनरूपमेव। तेषां यत्किञ्चित् अर्थप्रतिपादकत्वस्य अव्यभिचारितया सूत्रे समर्थग्रहणं विग्रहवाक्यार्थाभिधानशक्तिपरम्। वृत्त्यर्थं वृत्तिवैकल्पिकत्वबोधनार्थं वृत्तिघटकपदस्वरूपबोधनार्थं च विग्रहघटकपदैः बोध्यते। स एव अर्थः समस्तरूपेणापि बोद्धव्यः इति वृत्तिविग्रहयोः समानार्थकत्वम् अवश्यं परिपालनीयम्। एवं वृत्तेः प्रतिद्वन्द्वितया प्रवृत्तेः विग्रहवाक्ये यो विशेषविशेषभावः स एव वृत्तावपि बोध्यते। अत एव विशेषविशेषभावव्यत्यासे वृत्तिविग्रहयोः अर्थवैपरीत्येव समासादिनी वृत्तिः न प्रवर्तते एव। अत एव आत्मनः पुत्रमिच्छति इत्यर्थे सुपात्मनः ख्यचु इति सूत्रेण इच्छार्थे ख्यच्प्रत्ययः विहितः। पुत्रीयति इति रूपं भवति। एवं महान्तं पुत्रमिच्छति इत्यर्थेपि ख्यच्प्रत्ययः इच्छार्थे भवितव्यं, परन्तु तथा ख्यच् न भवत्येव। यतो हि यो अर्थः महान्तं पुत्रमिच्छति इति वाक्येन गम्यते सोऽर्थः महान्तं पुत्रीयति इत्यनेन वृत्त्या न गम्यते। अतः वृत्तिविग्रहयोः समानार्थकत्वाभावात् पुत्रमिति इच्छति इत्यर्थेव ख्यच् प्रत्ययो भवति, न तु महान्तं पुत्रमिच्छति इत्यर्थे। तत्र वाक्यप्रयोग एव साधुः इति मुनित्रिय कर्तृकव्यवस्था। सुपात्मनः ख्यचु इति सूत्रस्य इषिकर्मणः येषितृसम्बन्धिनः सुबन्ताद् इच्छायामर्थे ख्यच् प्रत्ययः। मीमांसकैरपि वृत्तिविग्रहयोः समानार्थत्वम् अवश्यं परिपालनीयम् इत्येव उक्तं। तेषामपि इष्टमेव। अन्यथा समासघटकपदानां समानाधिकरण्याभावात् समासो न भवति, समासो न स्यात् इति तैरुक्तम्।
एवं व्यधिकरणसमासेपि समाससिद्ध्यर्थं समासावस्थायां समस्यमानानि पदानि समानाधिकरणानि इत्यभ्युपेतव्यानि। अतएव निषादानां स्थपतिः निषादस्थपतिरिति षष्ठीसमासे निषादसम्बन्ध्यभिन्नः स्थपतिरिति विग्रहवाक्यात् जायते। तस्माद् यो अर्थः अभिदधाति स एव अर्थः समस्तपदार्थादिपि बोद्धव्यः समस्तपदादिपि बोद्धव्यः। तदर्थमेव निषादपदस्य तत्सम्बन्धनि लक्षणा आश्रयणीया। लक्षण अनाश्रयणे निषादसम्बन्ध्यभिन्नः स्थपतिरिति समस्तपदात् निषेधसम्बन्धवान् स्थपतिरिति विग्रहवाक्यादर्थप्रतीच्य वृत्तिविग्रहयोः समानार्थकत्वं नैव परिपालितं भवेत् इति मीमांसकैः उक्तम्। अतः षष्ठीसमासे निषादस्थपतिरित्यत्र लक्षणाश्रित्या मीमांसकैः। एवं राजपुरुषः इत्यादौ राज्ञपुरुष इति विग्रहवाक्यात् राजसम्बन्धवान् इति समस्तात् राजसम्बन्धप्रकारक आश्रिता संसर्गक बोधोत्पत्त्या राजपुरुष इति समासात् राजसम्बन्ध्य अभिन्नपुरुषः इति वृत्तिविग्रहयोः भिन्नार्थत्वम् आयाति। समानार्थकत्व तत्र नियमपरिपालनाय राजा च असौ पुरुषस्य इति प्रथमान्तेर्विग्रहः प्रदर्शनीयः न तु भिन्नविभक्त्यन्तैः राज्ञः पुरुषः इत्येवं रूपेण इति मीमांसकानां सिद्धान्तः। तथा वाक्यप्रदर्शनं तु समासघटकपदानां स्पष्टीकरणार्थमेव। राजा चासौ पुरुषस्य इति विग्रहवाक्यप्रदर्शनेऽपि नीलोत्पलादाविव न कर्मधारयत्वापत्तिः। यत्र श्रुत्या सामानाधिकरण्यो तत्र कर्मधारयः यथा नीलोत्पलादौ। यत्र तु षष्ठ्यर्थलक्षणया सामानाधिकरण्यो अस्मन्मते मीमांसकमते तत्र षष्ठीसमासः। इति भेदस्य सत्त्वात् नीलोत्पलमित्यादौ यथा कर्मधारयः तथा चित्रगुरित्यादौ न कर्मधारयत्वा राजपुरुषः इत्यादवपि न कर्मधारयत्वापत्तिः। एवं चित्रगुरित्यादीनां चित्राणां गवाम् अयम् इत्येव विग्रहः न तु वैयाकरणोक्तरीत्या चित्राः गावः यस्य सः इति। वैयाकरणमतरीत्या तु यत्सम्बन्धिनः चित्रा गावः इति वाक्यात् चित्राभिन्नगोस्वामी इति समस्तपदाच्च अर्थसिद्ध्या वृत्तिविग्रहयोः समानार्थकत्वं नैव सिद्ध्यत्येव। किञ्च वृत्तिवाक्ययोः भिन्नार्थकत्वे व्यस्तसमस्तयोः वृत्तितदभावयोः सिद्ध्या समासाभावपक्षे वाक्यसिद्ध्यर्थं विभाषा इति भगवतः पाणिनेः सूत्रकरणम् अनर्थकं स्यात्। तस्मात् कर्मधारये एव तत्पुरुषे राजपुरुषः इत्यस्य राजा चासौ पुरुषस्येति बहुव्रीहि समासादौ चित्रगुः इत्यादौ चित्राणां गवाम् अयमिति च विग्रहः कर्तव्यः प्रदर्शनीयश्च। तदैव वृत्तिविग्रहयोः समानार्थकत्वपरिपालनौ घटते इत्येवं रीत्या मीमांसकैः वृत्तिविग्रहयोः समानार्थकत्वपरिपालनौ स्पष्टीकृतं। विग्रहवाक्ये वैलक्षण्यं च प्रदर्शितम्। एवं स्थिते मीमांसकमतविषये नाम वृत्तिविग्रहयोः
समानार्थकत्व परिपालन विषये दीक्षितकौण्डभट्टादीनाम् अयमाशयः। वस्तुविग्रह्यो समानाधिकरण्यो अवश्यं परिपालनीयमेव। मासजातः इत्यादि तत्पुरुषे उत्तरपदार्थस्य जातार्थस्यैव प्राधान्यबोधना एव। मासो जातस्य यस्य सः इति विग्रहवाक्ये यस्य सः इति निर्देशः। यस्य मासो जातस्य स मासजातपदार्थः इति विग्रहवाक्यात् बोधः। एवञ्च मासजातः इत्यत्र मासपरिच्छेदको जातः इति विग्रहवाक्यात् वृत्त्या तु अन्यथा च इति विशेषण विशेष्य भाव व्यत्यासेनैव बोधः जायते। तथैव चित्रगुरित्यादौ चित्राः गावः यस्य सः इत्यत्र अन्यपदार्थप्राधान्यबोधनायैव यस्य सः इति निर्देशः। अत्र तावत् द्वाभ्यामपि प्रथमैव विभक्तिः चित्राः गावः इति। यतः बहुव्रीहि समानाधिकरणानाम् इति कात्यायनवचनात्। तथा च मासजात इत्यत्र यथा विशेषण विशेष्यभाव व्यत्यासेनैव बोधः जायते तथा चित्रगुरित्यादि बहुव्रीहावपि यत्सम्बन्धिन्यः चित्राः गावः इति विग्रहवाक्येन चित्राभिन्नगोस्वामी इति वृत्त्या च विशेषण विशेष्यभाव व्यत्यासेनैव बोधः जायते। एतादृश विशेषण विशेष्यभाव व्यत्यासः राजपुरुष इत्यादि बहुषु स्तरेषु दरीदृश्यते। अत्र च हेतुः अलौकिक प्रक्रियावाक्ये समर्थपद विधि सूत्रबोधित एकार्धीभावस्य आरोप एव। स्पष्टीकृतं च एतत्सर्वं वाक्यपदीये तत्र भवता भर्तृहरिणा एवं आख्यातं तद्धितार्थस्य यत्किञ्चिदुपदर्शकं गुणप्रधानभावस्य तत्र दृष्टो विपर्ययः इति। अयमेव श्लोकः वैयाकरणमतोन्मज्जननामककारिका ग्रन्थे आख्यातं तद्धितकृतोः यत्किञ्चिदुपदर्शकं गुणप्रधानभावादौ तत्र दृष्टो विपर्ययः इत्येवं रीत्या कारिकायां तद्धितग्रहणं कृतु इत्यस्याः उपलक्षणव्यत्यासेन किञ्चित् पाठभेदेन आख्यातं तद्धितकृतो इति भट्टोजिदीक्षितेन स्वग्रन्थे जग्रन्थः पठिता च। तद्धितकृतोरित्यस्य तद्धितार्थकृतार्थयोरित्यर्थः। आख्यातं विवरणवाक्यघटकाख्यातम् इत्यर्थः। भावप्रधान तिङन्तार्थविहितस्यापि सत्त्वप्रधानार्थकबोधकवतु विशेषविशेष्यभावविपर्ययो दृष्टः तत्र दृष्टो विपर्ययः इति। विवरणविव्रियमाणयोः विशेषविशेष्यभावविपर्ययः दृष्टः इति कारिकायाः अर्थः। एवं कृत्तद्धितान्तयोः प्राधान्य अप्राधान्यम् आख्यायते। व्यापारस्यैव प्राधान्यं कृदन्ते तद्धितान्ते च प्रत्ययार्थस्य अप्राधान्यं प्रकृत्यर्थस्यैव प्राधान्यं व्यापारस्य इति हरिदीक्षितकौण्डभट्टादिभिः अनया कारिकया स्पष्टीकृतः। यदुक्तं मीमांसकैः विग्रहस्वरूपं तत्तु अयुक्तं। यतो हि राजपुरुषः चित्रगुरित्यादौ राजा च असौ पुरुषश्च इति चित्राणां गवाम् अयम्
इत्यादिरीत्या विग्रहस्वीकारे मीमांसकैः प्राप्तोदकः कृतविश्वः इत्यादि अषष्ट्यर्थबहुव्रीहो कर्तृकर्मादिप्राधान्यं न सिद्ध्यति। वृत्तिवाक्योः महाविप्रकर्षापत्तेः तत्र प्राप्तस्य उदकस्य अयम् इति विग्रहस्वीकारे कर्मणः अप्राधान्यात् समासेन तस्य अनभिहितत्वेन अनभिहिते कर्मणि द्वितीयापत्य प्राप्तोदकं ग्रामः इति साधुप्रयोगः स्यात्। द्वितीयान्तः प्राप्तोदकः इति न प्राप्तोदकम् इति प्रयोगः साधुप्रयोगः स्यात्, तत्तु न सिद्ध्यति। किञ्च यथा विग्रहस्वीकारे परिनिष्ठितपदानां तदर्थप्रतिपादनाय प्रयोगसम्भवे उपस्थितिपरित्यागेन अनुपस्थितपदघटितलौकिकविग्रहवाक्यकल्पनया अनौचित्याच्च अपि च न केवलम् उच्चर्थबोधना एव विग्रहवाक्यप्रयोगः किन्तु वृत्तेः वैकल्पिकत्वबोधनार्थमपि। तत्तु चित्राः गावः यस्य सः इत्येवंविधविग्रहवाक्यादेव सिद्ध्यति, न तु चित्राणां गवाम् इत्यनेन। तस्मात् चित्राः गावः यस्य सः राज्ञः पुरुषः प्राप्तम् उदकं यं सः इत्यादि रीत्यैव विग्रहवाक्यप्रदर्शनं प्रामाणिकं न्याय्यञ्च। एवमेव अक्षैः दीव्यति इत्यर्थे तेन दीव्यति खनति जयति जितम् इति सूत्रेण दीव्यति इत्यर्थे ठक् प्रत्यये आक्षिक इति भवति। एवं कुम्भं करोति इत्यर्थे कर्मण्यणु इति सूत्रेण कुम्भशब्दे उपपदे अण् प्रत्यये कुम्भकार इति भवति। अक्षकरणकव्यापाराश्रयः कुम्भोत्पत्त्यनुकूलव्यापाराश्रयः इति शाब्दपदः। अक्षैर्दीव्यति इति विग्रहवाक्यात् अक्षकर्णिका देवनानुकूला भावना, कुंभं करोति इति विग्रहात् कुंभोत्पत्त्यनुकूला भावना इत्येवं शाब्दबोधः जायते। सत्त्वप्रधानानि नामानि इति निरुक्तवचनात् प्रत्ययार्थकर्तुः प्राधान्यमिति व्यापाराश्रयबोधः। तिङन्ते अक्षैर्दीव्यति कुंभं करोति इत्यादौ भावप्रधानमाख्यातमिति निरुक्तवचनात् धात्वर्थभावनाया एव प्राधान्यं तथैव बोधः। एतदर्थमेव कारिकायान्दीक्षितेन भर्तृहरिणा च तत्र दृष्टो विपर्ययः इत्युक्तं। प्रत्यये कारकाणाम् आख्याते भावनायाः प्राधान्यं वदतां मीमांसकानामपि अयञ्च विषयः सम्मत एव। गुणप्रधानभावांशव्यत्यासः न विवरणबोधकः। वृत्तिविग्रहयो समानार्थत्वानुरोधेन चित्रणाङ्गवाम् अयमिति रीत्या विगृह्णद्भिः मीमांसकैः कुम्भं करोति इत्यादौ निरुक्तरीत्यैव विशेषण विशेष्य भावव्यत्यासस्य स्वीकृतत्वात् न तस्य विवरणबाधकत्वं। तथा च विशेषण विशेष्य भावांशे समानार्थकत्वविरहेपि अन्यांशे विवरणत्वं शक्तिनिर्णायकत्वं च समानार्थत्वात् स्यादिति तात्पर्यम्। एवञ्च वृत्तिविग्रहयोः समानार्थकत्वनियमः विशेषण विशेष्य भावातिरिक्त एव। अयमत्र मीमांसकानाम् आशयः। मुनित्रयसम्मत विशिष्टशक्तिं विग्रहस्वरूपं च स्वीकर्तॄणां वैयाकरणानां सिद्धान्तस्य जैमिनीये
निषादच्चपत्यधिकरण सिद्धांत विरोधः प्रसज्यते तत्र हि ऐन्द्रं वास्तुमयं चरुन्निर्वपेतु इत्युपकृत्य एतया निषादस्तपतिं याजयेतु इति च वाक्यं श्रूयते। तत्र च एवं संशयः उद्भावितः मीमांसाशास्त्रे। निषादानां स्थपतिः प्रभुरिति षष्ठीसमासाश्रयणेन वा निषादः स्थपतिः यस्येति बहुव्रीह्याद्याश्रयणेन वा निषादः अधिकारी त्रैवर्णिकः अधिकारी उत निषेधश्चासौ स्थपतिश्चेति कर्मधारयाश्रयणे स्थपतिः प्रभुः निषादः अधिकारी भवति। कपक्षः अत्र आश्रयणीयः इत्येवं संशयः तत्र प्रदर्शितः मीमांसकैः। तत्र विदुषः वेदाधिकारिणः अग्निहोत्रिणः त्रैवर्णिकस्यैव अधिकारिकल्पनं कार्यम् इति पूर्वपक्षे बहुव्रीहेः षष्ठी तत्पुरुषः प्रबलः कुतः अन्तरङ्गत्वात् ततः कर्मधारयः अन्तरङ्गत्वात् प्रबलः एवञ्च प्रबलस्य कर्मधारयस्य आश्रयणेन निषादस्यैव स्थपतेरधिकारः कल्प्यः। वचनप्रामाण्यात् तु निषादस्य तद्यागोपयोगी वेदाधिकारः कल्प्यते इति तत्र सिद्धान्तितम्। एवं तत्पुरुषादिसमासेष्वपि अन्तरङ्गबहिरङ्गभावः एकार्थीभावरूपविशिष्टशक्तिवादे नोपपद्यते इति मीमांसकाः। तदा वैयाकरणैः एवं समाधानमुक्तं। तदर्थमेव पर्यवस्यच्छाब्दबोध अविदूरप्राक्षणस्थिते शक्तिगृहे अंतरंगत्व बहिरंगत्व चिंतनम् इति वैयाकरणमतोन्मज्ज नामक कारिका ग्रंथे दीक्षितेन लिखितम्। पर्यवश्चासौ शाब्दबोधश्च तस्मात् अविदूरश्च असौ प्राक्षणश्च तदानीन्तन लाघवमादाय निषादस्तपत्यधिकरण विरोधः नास्ति इति तस्य श्लोकस्य भावः। तत्पुरुषसमासीय शक्तिग्रहापेक्षया बहुव्रीहि संज्ञक पद समुदायीय शक्तिग्रहस्य बहिरंगत्वम्। एवं तत्पुरुष समासीय शक्तिग्रहापेक्षया कर्मधारीय शक्तिग्रहस्य अंतरंगत्वम्। एवं रीत्या शक्तिज्ञानजन्य पदार्थोपस्थित अंतरंग बहिरंग भावो द्रष्टव्यः। एवंच तत्पुरुषादीनां शक्यार्थ प्रतिपादकत्व अविशेषेपि निरुक्तरीत्या शक्तिग्रहाधिकारिकं अंतरंग बहिरंग भावं आदायैव अधिकरण विरोधा भावः स्पष्टमेव। निषादस्तपति शब्दस्य अंतरंगत्वेन निषादरूपस्थपतौ शीघ्रोपस्थितिजनकत्वानुकूलात् सामर्थ्यात् शक्तिरिति भगवतः जैमिनेः सूत्रस्य स्थपतिर्निषादः स्यात् शब्दसामर्थ्यात् इति तस्य सूत्रस्य अर्थः। अतएव कारिकायाम् अंतरंग बहिरंग शब्दौ लाघव गौरवपरौ निषादस्तपति शब्दस्य नानार्थोपस्थितौ नानार्थे तात्पर्य विशेषात् विशेषावगतिरिति न्यायेन तात्पर्य विषयीभूतार्थस्यैव बोधः नान्यस्येति तात्पर्यकल्पकं तु
लाघवादिकम् इति तदधिकरणतात्पर्यं। यथा यष्टि प्रवेशय इत्यादि प्रयोगेषु यष्टिकर्मक आनरूपार्थस्य निराबाधेन सिद्धावपि यष्टिधरकर्मकतात्पर्यसत्त्वे यष्टिपदस्य यष्टिधरेषु लक्षणा सर्वैः स्वीक्रियते एव खलु। तद्वदेव निषादस्थपदिशब्देपि लक्षणा दुर्वारेव। तस्मात् समासान्तरजन्यबोधस्य तात्पर्याभावेनैव वारणीयं न्याय्यम्। अतः तत्पुरुषादिवृत्तौ एकार्धीभावरूपविशिष्टशक्तिस्वीकारे न जैमिनीयाधिकरणविरोधः इति सर्वं समञ्जसमेव।